गोपाल सहस्त्र नाम का पाठ नित्य प्रति श्रवण करने से श्री राधा गोविंद सरकार की कृपा प्राप्त होती है तथा मनुष्य की सभी मनीक्षित कामनाएं पूर्ण होती हैं। अतः आइए ठाकुर जी के चरणों में अपना ध्यान लगाते हुए गोपाल सहस्त्र नाम का बड़े ही भाव से श्रद्धा से श्रवण करेंगे। अपने हाथ में जल लेकर के पहले विनियोग करेंगे। ओम अस्य श्री गोपाल सहस्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः गोपालो देवता कामो बीजं माया शक्तिः चंद्रः कीलकं श्री कृष्ण चंद्र भक्ति रूप फल प्राप्तये तथा च सकल मनीक्षित कामना सिद्धये च श्री गोपाल सहस्रनाम पाठे विनियोगः। ऐसा कहकर के जल छोड़ देंगे किसी पात्र में और अब न्यास करेंगे। ओम क्लां अंगुष्ठाभ्यां नमः, ओम क्लीं तर्जनीभ्यां नमः, ओम क्लूं मध्यमाभ्यां नमः, ओम क्लैं अनामिकाभ्यां नमः, ओम क्लौं कनिष्ठिकाभ्यां नमः, ओम क्लः करतल कर पृष्ठाभ्यां नमः। हृदयादि न्यास करेंगे। ओम क्लां हृदयाय नमः, ओम क्लीं शीर्षे स्वाहा, ओम क्लूं शिखायै वखट, ओम क्लैं कवचाय हुं, ओम क्लौं नेत्रत्रयाय वौखट, ओम क्लः अस्त्राय फट। अथ ध्यानम्। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं, नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम्, सर्वांगे हरिचंदनं सुललितं कंठे च मुक्तावली, गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः, फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं, श्रीवत्साङ्कमुदार कौस्तुभधरं पीताम्बरं सुन्दरं, गोपीनां नयनोत्पलार्चिततनुं गोभृशङ्घावृतं, गोविंदं कलवेणुवादनपरं दिव्यांगभूषं भजे। अथ गोपाल सहस्रनाम स्तोत्रः प्रारभ्यते। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः, श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः, धरणीपालको धन्यः पुण्डरीकः सनातनः, गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतो मुखः, आदिकर्ता महाकर्ता महाकालः प्रतापवान्, जगज्जीवो जगद्धाता जगद्भर्ता जगद्वशुः, मत्स्यो भीमः कुहु भर्ता हर्ता वाराहमूर्तिमान्, नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः, गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः, कमलामुखलोलाक्षः पुण्डरीकशुभावः, दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः, गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः, गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः, नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः, सर्वमङ्गलदाता च सर्वकामप्रदायकः, आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः, गजगामी गजोद्धारी कामे कामकलानिधिः, कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः, मालाकारः कृपाकारः कोकिलास्वरभूषणः, रामो नीलाम्बरो देवो हलिदुर्मदमर्दनः, सहस्राक्षपुरीभेत्ता महामारी विनाशनः, शिवः शिवतमो भेत्ता बलारातिप्रपूजकः, कुमारी वरदायी च वरेण्यो मीनकैतनः, नरो नारायणो धीरो राधापतिरुदारधीः, श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः, वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः, रेवती रमणो रामश्चञ्चलश्चारुलोचनः, रामायण शरीरोऽयं रामी रामः श्रियः पतिः, शर्वरः शर्वरी सर्वत्र शुभदायकः, राधा राधयितो राधी राधाचित्तप्रमोदकः, राधारतिसुखोपेतो राधा मोहन तत्परः,
राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधा लिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृंदापतिः कोशनिधि कोपशोक विनाशकः चंद्रापतिश्चंद्रपतिश्चंडको दंडभंजनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभंजनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेली हलधर प्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवदोमलः नागो नवाम्भो विरदो वीरः वरदो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रृगालः गमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातकः द्वारकावास तत्त्वज्ञो हुताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्षो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः फली महामानी दामबद्धा वै शमी भक्तानुकारी भगवान् केशवो अचलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमलामुखुलोलाक्षः कमलामुखुलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीच क्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधोमरः माधवो मधुआ माध्वी माध्वीको माधवो मधु मुञ्जाटवीगाहमानो धेनुकादिर्धरात्मजः वंशी वटविहारी च गोवर्धनवनाश्रयः तथा तालवनो देशी भाण्डीरवनशङ्खः तृणावर्तकथाकारी वृषभानुसुतापतिः राधा प्राणशमो राधा वदनाब्ज मधुव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुह कामः कामादिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदीपवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलोग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुनावरदाता च काश्यपस्य वरप्रदः शङ्खचूडवदोद्धामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनशखो विराधवद्कारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसरो भामो भामुको भ्रामको हरिः शरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम सौभाढ्यो जालंधर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रमिस्तमोहावन्निश्च बाणवो बडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः
गंगा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गंडकी सरयूस्तथा राजसस्तामसः शत्वी सर्वांगी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभ शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालवलाहकः शिवो रुद्रो नलो नीलो लांगली लांगलाश्रयः पारदः पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखिः वृषो वृषा कपिः कालः काली दमनकारकः कुब्या भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुंदरः द्वादशारण्य संभोगी शेषनागफणालयः कामः श्यामः सुखः श्रीधः श्रीपतिः श्रीनिधि कृतिः हरिर्हरो नरो नारो नरोत्तम सुप्रियः गोपाली चित्तहर्ता च कर्ता संसार तारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्माधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनी महाध्यक्षो महावन्द्यो महामुनिः शैमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः गोपाल रमणी भरता साम कुष्ठ विनाशनः रुक्मिणी हरणः प्रेम प्रेमी चंद्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः श्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकर्णक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयोऽङ्गुली गुग्गुली मार्गी शाखी वटः पिप्पलकः कृति म्लेच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीनो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोऽब्धिकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कमलास्तरो रामो रामायण प्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भाविभयापयः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी याम विधायकः वंशुली पांशुः पाण्डुर्अर्जुनवल्लभः ललिता चंद्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बद्रीश्रयः बद्रीवन् सम्प्रीतो व्यासः सत्यवती सुतः अमरारिर्निहन्ता च सुधा सिन्धुर्विधुदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो अप्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो अनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदा वत्सलो हरिः शिवः शङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयक्ष सर्वज्ञः कमलारूपतत्परः
ऋषिकेशः पीतवासो वसुदेव प्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभो पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः सक्टासुरसंहारी बकासुरविनाशनः धेनुकासुरसंघातः पूतनारिनृकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो अप्रत्यर्कः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरा शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मत्सौन्दर्यो जगन्मोहन विग्रह मन्दस्मितमो गोपो गोपिका परिवेष्टितः हुल्लारविन्दनयनश्चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो बर्हि बर्हावतंशकः मुरलीननदालादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रुयुगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टसत्तुर्निवर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभानः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधा मन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः श्रृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्यो भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्ष्मणः समुपासितः सुधाकरकुले जातो अनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः अस्मानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंघः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषस्तद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थसिन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो अभयङ्करः उपेन्द्रेन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जये अव्याहतबलैश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगिहृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तर्संस्थितः देहेन्द्रियमनः प्राणो साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः
समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चौरजारशिखामणिः परञ्ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजोराशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनाः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताघौगुणकन्तनः अपार करुणा सिन्धुर्भगवान् भक्ततत्परः। श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम संपूर्णम्।